16వ सर्ग प्रशस्यतु प्रशस्तव्यां प्रशस्यतु प्रशस्तव्यां सीतां तां हरिपुंगवः सीतां तां हरिपुंगवः गुणाभिरामं रामं च गुणाभिरामं रामं च पुनश्चिन्तापरो भवत् पुनश्चिन्तापरो भवत् समुहूर्तमिव ध्यात्वा समुहूर्तमिव ध्यात्वा बाष्पपर्याकुलेक्षणः बाष्पपर्याकुलेक्षणः सीतामाश्रित्य तेजस्वी हनुमान् विललापः हनुमान् विललापः मान्या गुरुविनीतस्य मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया लक्ष्मणस्य गुरुप्रिया यदि सीतापि दुःखार्ता यदि सीतापि दुःखार्ता कालो हि दुरतिक्रमः कालो हि दुरतिक्रमः रामस्य व्यवसायज्ञ रामस्य व्यवसायज्ञ लक्ष्मणस्य च धीमतः लक्ष्मणस्य च धीमतः नात्यर्थं क्षुभ्यते देवी नात्यर्थं क्षुभ्यते देवी गंगेव जलदागमे गंगेव जलदागमे तुल्यशीलवयोवृत्तां तुल्यशीलवयोवृत्तां तुल्याभिजनलक्षणां तुल्याभिजनलक्षणां राघवोर्हति वैदेही राघवोर्हति वैदेही तं चेयमसि ते क्षणा तं चेयमसि ते क्षणा तां दृष्ट्वा नवहेमाभां तां दृष्ट्वा नवहेमाभां लोककान्तामिव श्रियं लोककान्तामिव श्रियं जगाम मनसा रामं जगाम मनसा रामं वचनं चेदमब्रवीत्
वचनं चेदमब्रवीत् अस्या हेतोर्विशालाक्ष्या अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः हतो वाली महाबलः रावण प्रतिमो वीर्ये रावण प्रतिमो वीर्ये कबन्धश्च निपातितः कबन्धश्च निपातितः विराधश्च हतः संख्ये विराधश्च हतः संख्ये राक्षसो भीम विक्रमः राक्षसो भीम विक्रमः वने रामेण विक्रम्य वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः महेन्द्रेणेव शम्बरः चतुर्दश सहस्राणि चतुर्दश सहस्राणि रक्षसां भीमकर्मणा निहतानि जनस्थाने निहतानि जनस्थाने शरैरग्निशिखोपमैः शरैरग्निशिखोपमैः खरश्च निहतः संख्ये खरश्च निहतः संख्ये त्रिशिराश्च निपातितः त्रिशिराश्च निपातितः दूषणश्च महातेजा दूषणश्च महातेजा रामेण विदितात्मना रामेण विदितात्मना ऐश्वर्यं वानराणां च ऐश्वर्यं वानराणां च दुर्लभं वालिपालितं दुर्लभं वालिपालितं अस्या निमित्ते सुग्रीवः अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकसत्कृतं प्राप्तवान् लोकसत्कृतं सागरश्च मया क्रान्तः सागरश्च मया क्रान्तः श्रीमान् नदनदीपतिः श्रीमान् नदनदीपतिः अस्या हेतोर्विशालाक्ष्याः अस्या हेतोर्विशालाक्ष्याः पुरी चेयं निरीक्षिता
पुरी चेयं निरीक्षिता यदि रामः समुद्रान्तां यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत् मेदिनीं परिवर्तयेत् अस्याः कृते जगच्छापि अस्याः कृते जगच्चापि युक्तमित्येव मे मतिः युक्तमित्येव मे मतिः राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा सीता वा जनकात्मजा त्रैलोक्यराज्यं सकलं त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम् सीताया नाप्नुयात् कलाम् इयं सा धर्मशीलस्य इयं सा धर्मशीलस्य मैथिलस्य महात्मनः मैथिलस्य महात्मनः सुता जनकराजस्य सुता जनकराजस्य सीता भर्तृदृढव्रता सीता भर्तृदृढव्रता उत्थिता मेदिनीं भित्त्वा उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते क्षेत्रे हलमुखक्षते पद्मरेणुनिभैः कीर्णा पद्मरेणुनिभैः कीर्णा शुभैः केदारपांशुभिः शुभैः केदारपांशुभिः विक्रान्तस्यार्यशीलस्य विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः संयुगेष्वनिवर्तिनः सृषा दशरथस्यैषा सृषा दशरथस्यैषा सृषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी ज्येष्ठा राज्ञो यशस्विनी
धर्मज्ञस्य कृतज्ञस्य धर्मज्ञस्य कृतज्ञस्य धर्मज्ञस्य कृतज्ञस्य धर्मज्ञस्य कृतज्ञस्य धर्मज्ञस्य कृतज्ञस्य धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः रामस्य विदितात्मनः रामस्य विदितात्मनः रामस्य विदितात्मनः रामस्य विदितात्मनः रामस्य विदितात्मनः इयं साधयिता भार्या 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 राक्षसीव समागता राक्षसीव समागता राक्षसीव समागता राक्षसीव समागता राक्षसीव समागता राक्षसीव समागता सर्वान् भोगान् परित्यज्य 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 भर्तृस्नेहबलात्कृता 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 अचिन्तयित्वा दुःखानि अचिन्तयित्वा दुःखानि अचिन्तयित्वा दुःखानि प्रविष्टा निर्जनं वनं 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 सन्तुष्टा फलमूलेन सन्तुष्टा फलमूलेन सन्तुष्टा फलमूलेन सन्तुष्टा फलमूलेन सन्तुष्टा फलमूलेन सन्तुष्टा फलमूलेन भर्तृशुश्रूषणे रता भर्तृशुश्रूषणे रता भर्तृशुश्रूषणे रता भर्तृशुश्रूषणे रता भर्तृशुश्रूषणे रता भर्तृशुश्रूषणे रता या परां भजते प्रीतिं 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 वनेऽपि भवने यथा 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 सेयं कनकवर्णाङ्गी सेयं कनकवर्णाङ्गी सेयं कनकवर्णाङ्गी सेयं कनकवर्णाङ्गी सेयं कनकवर्णाङ्गी सेयं कनकवर्णाङ्गी नित्यं सुस्मितभाषिणी नित्यं सुस्मितभाषिणी नित्यं सुस्मितभाषिणी नित्यं सुस्मितभाषिणी नित्यं सुस्मितभाषिणी नित्यं सुस्मितभाषिणी सहते यातनामेतां सहते यातनामेतां सहते यातनामेतां सहते यातनामेतां सहते यातनामेतां सहते यातनामेतां अनर्थानाम भागिनी अनर्थानाम भागिनी अनर्थानाम भागिनी अनर्थानाम भागिनी अनर्थानाम भागिनी अनर्थानाम भागिनी इमां तु शीलसम्पन्नाम् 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 द्रष्टुमर्हति राघवः द्रष्टुमर्हति राघवः द्रष्टुमर्हति राघवः द्रष्टुमर्हति राघवः द्रष्टुमर्हति राघवः द्रष्टुमर्हति राघवः रावणेन प्रमथिताम् रावणेन प्रमथिताम् रावणेन प्रमथिताम् रावणेन प्रमथिताम् रावणेन प्रमथिताम् रावणेन प्रमथिताम् प्रपामिव पिपासितः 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 अस्यानूनं पुनर्लाभात् अस्यानूनं पुनर्लाभात् अस्यानूनं पुनर्लाभात् अस्यानूनं पुनर्लाभात् अस्यानूनं पुनर्लाभात् अस्यानूनं पुनर्लाभात् राघवः प्रीतिमेष्यति राघवः प्रीतिमेष्यति राघवः प्रीतिमेष्यति राघवः प्रीतिमेष्यति राघवः प्रीतिमेष्यति राघवः प्रीतिमेष्यति राजा राज्यपरिभ्रष्टः राजा राज्यपरिभ्रष्टः राजा राज्यपरिभ्रष्टः
परिभ्रष्टः राजा राज्य परिभ्रष्टः राजा राज्य परिभ्रष्टः राजा राज्य परिभ्रष्टः पुनः प्राप्येव मेदिनी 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 कामभोगैः परित्यक्त्वा कामभोगैः परित्यक्ता कामभोगैः परित्यक्ता कामभोगैः परित्यक्ता कामभोगैः परित्यक्ता कामभोगैः परित्यक्ता हीना बन्धुजनेन च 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 धारयत्यात्मनो देहम् धारयत्यात्मनो देहम् धारयत्यात्मनो देहम् धारयत्यात्मनो देहम् धारयत्यात्मनो देहम् धारयत्यात्मनो देहम् तत्समागमकाङ्क्षिणी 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 नैषा पश्यति राक्षस्यो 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 नेमान् पुष्पफलद्रुमान् नेमान् पुष्पफलद्रुमान् नेमान् पुष्पफलद्रुमान् नेमान् पुष्पफलद्रुमान् नेमान् पुष्पफलद्रुमान् नेमान् पुष्पफलद्रुमान् एकस्थहृदयानूनम् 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 राममेवानुपश्यति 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 भर्ता नाम परं नार्य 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 भूषणं भूषणादपि भूषणं भूषणादपि भूषणं भूषणादपि भूषणं भूषणादपि भूषणं भूषणादपि भूषणं भूषणादपि येषा तु रहिता तेन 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 भूषणार्हा न शोभते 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 दुष्करं कुरुते रामो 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 हीनो यदनया प्रभुः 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 धारयत्यात्मनो देहम् धारयत्यात्मनो देहम् धारयत्यात्मनो देहम् धारयत्यात्मनो देहम् धारयत्यात्मनो देहम् धारयत्यात्मनो देहम् न दुःखेनावसीदति न दुःखेनावसीदति न दुःखेनावसीदति न दुःखेनावसीदति न दुःखेनावसीदति न दुःखेनावसीदति इमामसितकेशां ताम् इमामसितकेशां ताम् इमामसितकेशां ताम् इमामसितकेशां ताम् इमामसितकेशां ताम् इमामसितकेशां ताम् शतपत्रनिभेक्षणाम् शतपत्रनिभेक्षणां शतपत्रनिभेक्षणां शतपत्रनिभेक्षणाम् शतपत्रनिभेक्षणां शतपत्रनिभेक्षणां सुखार्हां दुःखितां दृष्ट्वा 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 ममापि व्यथितं मनः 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 क्षितिक्षमा पुष्करसन्निभाक्षी क्षितिक्षमा पुष्करसन्निभाक्षी क्षितिक्षमा पुष्करसन्निभाक्षी क्षितिक्षमा पुष्करसन्निभाक्षी क्षितिक्षमा पुष्करसन्निभाक्षी क्षितिक्षमा पुष्करसन्निभाक्षी या रक्षिता राघवलक्ष्मणाभ्याम् या
रक्षिता राघव लक्ष्मणाभ्यां या रक्षिता राघव लक्ष्मणाभ्यां या रक्षिता राघव लक्ष्मणाभ्यां सा राक्षसीभिर्विकृते क्षणाभिः सा विकृते क्षणाभिः सा राक्षसीभिर्विकृते क्षणाभिः सा राक्षसीभिर्विकृते क्षणाभिः संरक्ष्यते सम्प्रति वृक्षमूले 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 हिमहतनलिनीव नष्टशोभा हिमहतनलिनीव नष्टशोभा हिमहतनलिनीव नष्टशोभा व्यसन परंपरया निपीड्यमाना व्यसन परंपरया निपीड्यमाना सहचर रहितेव चक्रवाकी सहचर रहितेव चक्रवाकी सहचर रहितेव चक्रवाकी जनकसुता कृपणां दशां प्रपन्ना जनकसुता कृपणां दशां प्रपन्ना जनकसुता कृपणां दशां प्रपन्ना कृपाणां कलम जनकसुता कृपणां जनकसुता कृपणां दशां प्रपन्ना जनकसुता कृपणां दशां प्रपन्ना अस्या हि पुष्पावनताग्रशाखाः अस्या हि पुष्पा अस्या हि पुष्पा वनताग्रशाखाः वनताग्रशाखाः अस्या हि पुष्पा वनताग्रशाखाः शोकं दृढं वै शोकं दृढं वै जनयन्त्यशोकाः जनयन्त्यशोकाः हिमव्यपायेन च हिमव्यपायेन च हिमव्यपायेन च मन्दरश्मिः मन्दरश्मिः हिमव्यपायेन च मन्दरश्मिः हिमव्यपायेन च मन्दरश्मिः अभ्युत्थितो नैका अभ्युत्थितो नैका
అభ్యుత్థితోనైక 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 సహస్రరశ్మిః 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 అభ్యుత్థితోనైక సహస్రరశ్మిః అభ్యుత్థితోనైక సహస్రరశ్మిః అభ్యుత్థితోనైక సహస్రరశ్మిః అభ్యుత్థితోనైక సహస్రరశ్మిః అభ్యుత్థితోనైక సహస్రరశ్మిః అభ్యుత్థితోనైక సహస్రరశ్మిః ఇత్యేవమర్థం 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 కపిరన్వవేక్ష్య కపిరన్వవేక్ష కపిరన్వవేక్ష కపిరన్వవేక్ష్య కపిరన్వవేక్ష కపిరన్వవేక్ష ఇత్యేవమర్థం కపిరన్వవేక్ష్య ఇత్యేవమర్థం కపిరన్వవేక్ష ఇత్యేవమర్థం కపిరన్వవేక్ష ఇత్యేవమర్థం కపిరన్వవేక్ష్య ఇత్యేవమర్థం కపిరన్వవేక్ష ఇత్యేవమర్థం కపిరన్వవేక్ష సీతేయమిత్యేవ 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 నివిష్టబుద్ధిః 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 సీతేయమిత్యేవ నివిష్టబుద్ధిః సీతేయమిత్యేవ నివిష్టబుద్ధిః సీతేయమిత్యేవ నివిష్టబుద్ధిః సీతేయమిత్యేవ వినిష్టబుద్ధిః సీతేయమిత్యేవ నివిష్టబుద్ధిః సీతేయమిత్యేవ నివిష్టబుద్ధిః సీతేయమిత్యేవ నివిష్టబుద్ధిః సీతేయమిత్యేవ నివిష్టబుద్ధిః సీతేయమిత్యేవ నివిష్టబుద్ధిః సంసృత్య తస్మిన్ సంసృత్య తస్మిన్ సంసృత్య తస్మిన్ సంసృత్య తస్మిన్ సంసృత్య తస్మిన్ నిషసాద వృక్షే నిషసాద వృక్షే నిషసాద వృక్షే నిషసాద వృక్షే నిషసాద వృక్షే నిషసాద వృక్షే సంసృత్య తస్మిన్ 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 నిషసాద వృక్షే బలిహరీణాం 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 వృషభస్తరస్వీ వృషభస్తరస్వి వృషభస్తరస్వి వృషభస్తరస్వీ వృషభస్తరస్వి వృషభస్తరస్వి బలిహరీణాం వృషభస్తరస్వీ బలిహరీణాం వృషభస్తరస్వి బలిహరీణాం వృషభస్తరస్వి ఇత్యార్షే ఇత్యార్షే శ్రీమద్ రామాయణే రామాయణే వాల్మీకీయే వాల్మీకియే ఆదికావ్యే ఆదికావ్యే సుందరకాండే సుందరకాండే షోడశ సర్గః సంపూర్ణం షోడశ సర్గः సంపూర్ణం పవనసుత హనుమాన్ కీ జై